जय श्रीराम। वसिष्ठो वामदेवश्च, वसिष्ठो वामदेवश्च, जाबालीरथ काश्यपः, जाबालीरथ काश्यपः, कात्यायनः सुयज्ञश्च, कात्यायनः सुयज्ञश्च, गौतमो विजयस्तथा, गौतमो विजयस्तथा। वसिष्ठो वामदेवश्च जाबालीरथ काश्यपः, वसिष्ठो वामदेवश्च जाबालीरथ काश्यपः, कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा, कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा। वसिष्ठो वामदेवश्च जाबालीरथ काश्यपः, कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा। अभ्यषिञ्चन्नरव्याघ्रम्, अभ्यषिञ्चन्नरव्याघ्रं प्रसन्नेना सुगन्धिना, प्रसन्नेना सुगन्धिना, सलिलेन सहस्राक्षं, सलिलेन सहस्राक्षं, वसवो वासवं यथा, वसवो वासवं यथा। अभ्यषिञ्चन्नरव्याघ्रं प्रसन्नेना सुगन्धिना, अभ्यषिञ्चन्नरव्याघ्रं प्रसन्नेना सुगन्धिना, सलिलेन सहस्राक्षं वसवो वासवं यथा, सलिलेन सहस्राक्षं वसवो वासवं यथा। अभ्यषिञ्चन्नरव्याघ्रं प्रसन्नेना सुगन्धिना, सलिलेन सहस्राक्षं वसवो वासवं यथा। ऋत्विग्भिर्ब्राह्मणैः पूर्वं, ऋत्विग्भिर्ब्राह्मणैः पूर्वं, कन्याभिर्मन्त्रिभिस्तथा, कन्याभिर्मन्त्रिभिस्तथा, योधैश्चैवाभ्यषिञ्चंस्ते, योधैश्चैवाभ्यषिञ्चंस्ते, सम्प्रहृष्टाः सनैगमैः, सम्प्रहृष्टाः सनैगमैः, ऋत्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तथा, ऋत्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तथा, योधैश्चैवाभ्यषिञ्चंस्ते सम्प्रहृष्टाः सनैगमैः, योधैश्चैवाभ्यषिञ्चंस्ते सम्प्रहृष्टाः सनैगमैः, ऋत्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तथा, योधैश्चैवाभ्यषिञ्चंस्ते सम्प्रहृष्टाः सनैगमैः। सर्वौषधिरसैर्दिव्यैर्, सर्वौषधिरसैर्दिव्यैर्देवतैर्नभसि स्थितैः, देवतैर्नभसि स्थितैः, चतुर्भिर्लोकपालैश्च, चतुर्भिर्लोकपालैश्च, सर्वैर्देवैश्च सङ्गतैः, सर्वैर्देवैश्च सङ्गतैः, सर्वौषधिरसैर्दिव्यैर्देवतैर्नभसि स्थितैः, सर्वौषधिरसैर्दिव्यैर्देवतैर्नभसि स्थितैः, चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः, चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः, सर्वौषधिरसैर्दिव्यैर्देवतैर्नभसि स्थितैः, चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः। ब्राह्मणा निर्मितं पूर्वं, ब्राह्मणा निर्मितं पूर्वं, किरीटं रत्नशोभितं, किरीटं रत्नशोभितं, अभिषिक्तः पुरायेन, अभिषिक्तः पुरायेन, मनुस्तं दीप्ततेजसं, मनुस्तं दीप्ततेजसं, ब्राह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितं, ब्राह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितं, अभिषिक्तः पुरायेन मनस्तं दीप्ततेजसं, अभिषिक्तः पुरायेन मनुस्तं दीप्ततेजसं, ब्राह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितं, अभिषिक्तः पुरायेन मनुस्तं दीप्ततेजसम्।